मृत्युञ्जय जपविधानम्। अस्य श्रीमृत्युञ्जयत्र्यम्बकमहामन्त्रस्य मैत्रावरुणपुत्रो वसिष्ठऋषिः, अनुष्टुप् छन्दः, श्रीमृत्युञ्जयत्र्यम्बकरुद्रो देवता, देवदेवौ प्रणवौ बीजशक्तिः। अत्र मूलमन्त्रेण करशुद्धिं कृत्वा प्रणवं करतलयोर्विन्यस्य व्याहृत्यादिमन्त्रपादचतुष्टयं करयोरङ्गुष्ठादि कनिष्ठिकान्तमङ्गुलीषु विन्यस्य तत्सर्वेण व्यापकन्यासं कृत्वा देहाङ्गन्याससमारभेत्। ॐ भूर्भुवः सुवः अङ्गुष्ठाभ्यां नमः, त्र्यम्बकाय जामहे तर्जनीभ्यां नमः, सुगन्धिं पुष्टिवर्धनं मध्यमाभ्यां नमः, ऊर्वारुकमिव बन्धनात् अनामिकाभ्यां नमः, मृत्योर्मुक्षीयमामृतात् कनिष्ठिकाभ्यां नमः, ॐ करतलकरपृष्ठाभ्यां नमः, त्र्यम्बकमिति शिरसि यजामः इति ललाटे सुगन्धमिति मुखे पुष्टिवर्धनमिति हृदये ऊर्वारुकमिति कुक्षौ इवेति नाभौ बन्धनादिति कट्यां मृत्योरित्योरुद्वये मुक्षिये जानुद्वये मेति जङ्गद्वये अमृतादिपदद्वये इति देहाङ्गन्यासं कृत्वा षडङ्गं न्याससमारभेत्। ॐ नमो भगवते त्र्यम्बकाय शूलपाणये स्वाहा, हृदयाय नमः। ॐ नमो भगवते रुद्रायामितमूर्तये मां जीवाशिरसे स्वाहा। ॐ नमो भगवते नीलकण्ठाय चन्द्रजटिने स्वाहा, शिखाय। ॐ नमो भगवते त्रिपुरान्तकाय हरां ह्रीं कवच। ॐ नमो भगवते त्रिलोचनाय ऋग्यजुस्सामाथर्वणमूर्तये नेत्र। ॐ नमो भगवते रुद्रायाग्नित्रयाय ज्वलस्व मां रक्ष रक्ष अघोर अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। ततश्चन्द्रमण्डलोपरि शुद्धपद्मासनचन्द्रवर्णम् स्रवदमृतपूर्णं चन्द्रकलाधरं योगमुद्राक्षमालां बद्धादरहस्तद्वयं धृतामृतपूर्णकनककलशोत्तरकरद्वयं सोमसूर्याग्निलोचनं बद्धपिङ्गजटाजूटं नागयज्ञोपवीतनं नागाभरणभूषितं व्याघ्रचर्माम्बरधरं भक्तानुकम्पिनं भस्मानुलेपनं श्रीरुद्रं ध्यात्वा स्नेहपूर्णेन मनसा पूर्वोक्तमार्गेणार्चमित्वा शरणं व्रजेत्। त्र्यम्बकमहादेवात्राहि मां शरणागतं जन्ममृत्युजरारोग्यै पीडितं कर्मबन्धन्यै तावकस्त्वद्गतप्राणा स्वच्चित्तोऽहं सदा मृडौ इति विज्ञाप्य देवेशं जपेन्मन्त्रं त्र्यम्बकं होमकाले हुतेन्मन्त्रं त्र्यम्बकमिति इति प्रार्थनां कृत्वा जपेत्। ॐ भूर्भुवः सुवः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् ऊर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् अपमृत्युपशुदमपेतस्य पथं जहि। अथानो अग्न्य आवहरायस्पोषगं सहस्रिणं ये ते सहस्रमयुतं पाशामृत्युमर्त्याय हन्तवे त्वा यज्ञस्य मायया सर्वनवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। मम अपमृत्युर्नश्यतो आयुर्वर्धतां यथाशक्तिजपं कुर्यात्। इति मृत्युञ्जय जपविधानं सम्पूर्णम्।